दशकम् 76 उत्थवदूत्यम् गत्वा सान्दीपनिमथ चतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृदं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृशप्रेमभारप्रणुन्नाः कारुण्येन त्वमभिविवश प्राहिणोरुद्धवं तं किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामास नन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्गिदा पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापा कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादीन् निजपरपितामप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्दो नगरसुदृशां हाहरे नाथपायाः आश्लेषाणाममृतवपुषो हन्दते चुम्बनानामुन्मादानां कुहकवचसां विस्मरेत् कान्दकावाम् रासक्रीडा लुलितललितं विश्लतत् केशपाशं मन्दोद्भिन्नश्रमजलगणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवशवजनैराकुला गोपिकास्तात् स्वत्सन्देशे प्रकृतिमनयत्सोऽथ भूयस्ताभिर्मुदितमदिभिस्त्वन्मयीभिर्वधूभिस्तत्तद्वार्ता सरसमनयद् कानिचिद्वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्ता इव प्रसरति मिथः सैव चोत्स्वापलापाः चेष्टाप्रायस्त्वदनुहृदयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुत्थवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रिये वा इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने मामित्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्रागनुभगमनं केवलं कार्यभाराद्विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगस्तुल्यो वा स्यादिति तव गिरा सोगरो निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा किं शास्त्रौखै किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुत्थवं तं दृष्ट्वा हृष्टो गुरुपुरपदे पाहि मामामयौखात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।